नमो नमः। मित्राणि, नवमकक्षायाः मणिका इति अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं षष्ठस्य अभ्यासस्य द्वितीयं भागं पठामः। अस्मिन् भागे अपि वर्तमानकालः अथवा लट्लकारः इत्येव विषयः पठनीयः अस्ति। पूर्वभागे वयं पठितवन्तः यत् प्रारब्धः अपरिसमाप्तः च कालः वर्तमानकालः भवति। एतं वर्तमानकालं वक्तुं लट्लकारस्य प्रयोगः भवति, यथा बालकः पठति इति। अधुना वर्तमानकालस्य अर्थात् लट्लकारस्य इतोपि कुत्र कुत्र प्रयोगः भवति इति जानीमः। अवधानेन पश्यन्तु, अत्र एकः निर्देशः दत्तः अस्ति। यः यस्य स्वभावः तं ज्ञापयितुमपि लट् अर्थात् स्वभावं सूचयितुम् अपि लट्लकारस्य प्रयोगं कुर्मः। स्वभावः अर्थात् प्रकृतिः। उदाहरणार्थं यथा सूर्यः प्रकाशते, प्रकाशनं सूर्यस्य स्वभावः भवति। अतः एतं स्वभावं वक्तुं वयं लट्लकारस्य प्रयोगं कुर्मः। प्रकाशते इति लट्लकारे आत्मनेपदे प्रथमपुरुषस्य एकवचनम् अस्ति। एवमेव नदी वहति, वहनं नद्याः स्वभावः खलु। अत एव वहति इति लट्लकारस्य प्रयोगः क्रियते। अधुना कस्तम्भस्य कर्तृपदानि खस्तम्भस्य क्रियापदैः सह मेलयन्तु। प्रथमस्तम्भे नद्यः, मेघः, मन्दाः, दीर्घसूत्री, विद्युत् इति कर्तृपदानि सन्ति। द्वितीयस्तम्भे विनश्यति, द्विषन्ति, वहन्ति, दीव्यति, गर्जति इति क्रियापदानि सन्ति। अत्र कर्तृपदम् उपयुक्तक्रियापदेन सह योजनीयम् अस्ति। यथा प्रथमं पदम् अस्ति नद्यः इति। नदीनां स्वभावः कीदृशः भवति? ताः सर्वदा वहन्ति खलु। अतः नद्यः इति कर्तृपदं वहन्ति इति क्रियापदेन सह मेलयामः। नदीनां स्वभावः वहनम्। अतः एव वहन्ति इति लट्लकारस्य प्रयोगः क्रियते। मेघानां स्वभावः कीदृशः भवति? ते गर्जनं कुर्वन्ति। अतः मेघाः इति कर्तृपदं गर्जन्ति इति क्रियापदेन सह मेलयामः। मेघानां स्वभावः गर्जनम्। अतः एव गर्जन्ति इति लट्लकारस्य प्रयोगः भवति। मन्दाः अर्थात् मूर्खाः। मन्दानां स्वभावः कीदृशः भवति? मन्दाः परस्परं द्विषन्ति। द्विषन्ति इत्युक्ते द्वेषं कुर्वन्ति। अतः मन्दाः इति कर्तृपदं द्विषन्ति इति क्रियापदेन सह मेलयामः। मन्दानां स्वभावः द्वेषणम्। अतः एव द्विषन्ति इति लट्लकारस्य प्रयोगः क्रियते। दीर्घसूत्री अर्थात् प्रत्येक कार्य को देर से करने वाला। दीर्घसूत्री जनस्य किं भवति? दीर्घसूत्री सर्वदा नाशं प्राप्नोति। अतः दीर्घसूत्री इति कर्तृपदं विनश्यति इति क्रियापदेन सह मेलयामः। दीर्घसूत्री नाशं प्राप्नोति। अतः एव विनश्यति इति लट्लकारस्य प्रयोगं कुर्मः। अन्तिमं कर्तृपदम् अस्ति विद्युत् इति। क्रियापदेषु चयनार्थम् एकमेव क्रियापदम् अवशिष्टम् अस्ति, दीव्यति इति। दीव्यति अर्थात् चमकती है अथवा चमकता है।
विद्युतः स्वभावः भवति देवनम्। अतः एव एतं स्वभावं वक्तुं दीव्यति इति लट्लकारस्य प्रयोगः क्रियते। एवं प्रकारेण नद्यः वहन्ति, मेघः गर्जति, मन्ताः द्विषन्ति, दीर्घसूत्री विनश्यति, विद्युत् दीव्यति इत्यादिषु वाक्येषु वयं पश्यामः यत् अधुना एव क्रियायाः आरम्भः न जातः अस्ति, न च इदानीमेव क्रियायाः समाप्तिः जाता अस्ति। तथापि सर्वत्र लट्लकारस्य क्रियापदानि दृश्यन्ते। कथमेवम्? आम्, समीचीनम्। यतः अत्र कर्तृपदानां स्वभावः उक्तः अस्ति। स्वभावं वक्तुमेव अत्र लट्लकारस्य प्रयोगः कृतः अस्ति। इतोपि लट्लकारस्य प्रयोगः कुत्र कर्तुं शक्यते इति पश्यामः। सावधानं शृण्वन्तु। वर्तमानस्य समीपस्थं भविष्यत्कालं भूतकालं च बोधयितुम् अपि लट्लकारस्य प्रयोगः भवति। अर्थात् वर्तमानकालस्य समीपे यः भविष्यत्कालः भवति तं भविष्यत्कालं वक्तुम् अपि लट्लकारस्य प्रयोगः भवति। तथैव वर्तमानकालस्य समीपे यः भूतकालः भवति तं भूतकालं वक्तुम् अपि लट्लकारस्य प्रयोगः भवति। प्रथमं भविष्यत्कालं वक्तुं लट्लकारस्य प्रयोगः कथं क्रियते इति पश्यामः। अधोलिखितं प्रश्नं तस्य उत्तरं च पठन्तु। कदा गमिष्यसि इति प्रश्नः। एष गच्छामि इति उत्तरम्। कदा गमिष्यसि अर्थात् तु कब जाएगा इति एषः प्रश्नः भविष्यत्काले अस्ति। अत्र गमनक्रियायाः आरम्भः न जातः अस्ति, परन्तु क्रिया शीघ्रं भविष्यति। अर्थात् अहम् अधुना एव गमिष्यामि। मम गमनं वर्तमानकालस्य समीपे अस्ति। अतः वर्तमानबोधकस्य लट्लकारस्य प्रयोगः क्रियते। एष गच्छामि इति। गच्छामि इति लट्लकारे उत्तमपुरुषे एकवचनम् अस्ति। एवमेव अग्रिमं प्रश्नं तस्य उत्तरं च पश्यन्तु। किं जलम् आनेष्यसि? उत्तरं भवति एष आनयामि। अत्रापि वयं पश्यामः यत् जलस्य आनयनं झटिति भविष्यति। अर्थात् वर्तमानस्य समीपे एव भविष्यति। अतः एव एष आनयामि इति उत्तरे आनयामि इति लट्लकारस्य प्रयोगः क्रियते। अधुना वर्तमानस्य समीपस्थं भूतकालं वक्तुं लट्लकारस्य प्रयोगः कथं क्रियते इति पश्यामः। अधोलिखितं प्रश्नं तस्य उत्तरं च पठन्तु। कदा आगतोऽसि इति प्रश्नः। एष आगच्छामि इति उत्तरम्। कदा आगतोऽसि अर्थात् तु कब आया? एषः प्रश्नः भूतकाले अस्ति। अत्र आगमनक्रिया सम्पन्ना अस्ति, इत्युक्ते पूर्वमेव समाप्ता जाता अस्ति। अर्थात् अहम् अधुना एव आगतवान्। मम आगमनं वर्तमानसमयस्य समीपे जातम् अस्ति। अतः लट्लकारस्य प्रयोगः क्रियते। एष आगच्छामि इति। अर्थात् अभि आयाहूं। आगच्छामि इति लट्लकारे उत्तमपुरुषे एकवचनम् अस्ति। एवमेव कदा तानि फलानि आनीतवान्? उत्तरं भवति एष आनयामि। अर्थात् अभिलाया। अत्रापि वयं पश्यामः यत् फलानाम् आनयनं बहु पूर्वं न जातम्, अधुना एव जातम् अस्ति। अर्थात् फलानि यस्मिन् काले आगतानि सः कालः
वर्तमानकालात् बहुदूरं नास्ति। अतः वर्तमानबोधकस्य लट्लकारस्य एव प्रयोगः क्रियते। आनयामि इति लट्लकारस्य क्रियापदम् अस्ति। एष आगच्छामि, एष आनयामि इति एतेषु वाक्येषु एष इति पदस्य प्रयोगः अधुना इत्यस्मिन् अर्थे क्रियते। अत्र एष इति शब्दस्य अर्थः अयम् इति नास्ति, अपि तु इदानीम् इति अस्ति। एवमेव अग्रिमेषु वाक्येषु अपि जानन्तु। अधुना अधोलिखितं वार्तालापं पूरयन्तु। अत्र प्रथमं वाक्यम् अस्ति, कदा वस्त्राणि वितरिष्यति? वितरिष्यति इत्युक्ते कब कपड़ों को बांटेगा अथवा बांटेगी। रिक्तस्थाने अस्य उत्तरं लिखामः, एष वितरामि इति, अर्थात् अभी बांटता हूँ अथवा अभी बांटती हूँ। वितरामि इति क्रियापदं लट्लकारे अस्ति। एवमेव कदा बालकेभ्यः भोजनं दास्यति, अर्थात् कब बच्चों को भोजन देगा अथवा भोजन देगी। उत्तरं भवति एष ददामि, अर्थात् अभी देता हूँ अथवा देती हूँ। ददामि इति क्रियापदं लट्लकारे अस्ति। कदा विद्यालयं गमिष्यति? गमिष्यति इत्युक्ते कब विद्यालय जाएगा अथवा कब जाएगी। एष गच्छामि, गच्छामि इति लट्लकारे अस्ति। कदा माता शिशवे गीतं गास्यति? एषा गायति, गायति इति लट्लकारे अस्ति। कदा छात्राः प्रार्थनां करिष्यन्ति? एते कुर्वन्ति, कुर्वन्ति इति लट्लकारस्य क्रियापदम् अस्ति। एतेषु वाक्येषु सर्वत्र वयं पश्यामः यत् या क्रिया भविष्यति सा वर्तमानकालस्य अतीव समीपे अस्ति। अतः उत्तरं वक्तुं वर्तमानकालसूचकस्य लट्लकारस्य प्रयोगः कृतः अस्ति। अधुना इतोपि काश्चन प्रश्नान् तेषाम् उत्तराणि च पश्यामः। भवान् एतान् पादपान् कदा सिक्तवान् इति, अर्थात् आपने इन पौधों को कब सिंचा? उत्तरं भवति एष सिंचामि, अर्थात् अभी ही सिंचा हूँ। सिंचामि इति क्रियापदं लट्लकारे अस्ति। कदा परिचारिका रुग्णाय औषधं दत्तवती? अर्थात् नर्स ने बीमार को कब दवाई दी? एषा ददाति, अर्थात् अभी दे दी। त्वं कदा एतत् परिधानं क्षालितवान्? एष क्षालयामि, क्षालयामि इति लट्लकारस्य क्रियापदम् अस्ति। त्वं कदा इदं भोजनं पक्ववान्? एष पचामि, पचामि इति लट्लकारे अस्ति। इदं कारयानं कदा आगतम्? एतत् आगच्छति, आगच्छति इति लट्लकारे अस्ति। एतेषु वाक्येषु सर्वत्र वयं पश्यामः यत् या क्रिया भूतकाले जाता सा वर्तमानकालस्य अतीव समीपे अस्ति। अतः उत्तरं वक्तुं वर्तमानकालसूचकस्य लट्लकारस्य प्रयोगः कृतः अस्ति। अधुना लट्लकारस्य अन्यं प्रयोगं पश्यामः। पश्यन्तु, अत्र एकः निर्देशः दत्तः अस्ति। यत् कार्यं प्रत्यहम् अथवा पुनः पुनः वा क्रियते तत्रापि लट् इति। एतस्य तात्पर्यम् अस्ति यत् यत् कार्यं वयं प्रतिदिनं कुर्मः अथवा पुनः पुनः कुर्मः तस्य कृते लट्लकारस्य प्रयोगः भवति। यथा उदाहरणम् अस्ति, मृगः प्रतिदिनं क्षेत्रं प्रविश्य सस्यं खादति इति। अत्र मृगः नियमेन प्रतिदिनं सस्यं खादति। अत्र क्रिया पुनः पुनः भवति। अतः
खादति इति लट्लकारस्य प्रयोगः क्रियते। अधुना अधोलिखितकथांशं पठामः। तस्मिन् कोटरे एकः वृद्धः गृध्रः प्रतिवसति। पक्षिणः तज्जीवनाय स्वाहारात् तस्मै किञ्चित् भोजनं ददति। तेन असौ जीवति। प्रतिदिनं च पक्षिशावकानां रक्षणं करोति। एकदा एकः मार्जारः तत्र प्रविशति। स गृध्रं प्रसादयति। पक्षिशावकान् आक्रम्य कोटरमानीय प्रत्यहं खादति इति। इदानीम् अस्य कथांशस्य लट्लकारस्य क्रियापदानि रेखाङ्कितानि कुर्वन्तु। अस्यां कथायां परस्मैपदक्रियापदानि सन्ति। अस्माभिः एतेषु लट्लकारस्य रूपाणि रेखाङ्कितानि कर्तव्यानि सन्ति। स्मरन्ति वा? लट्लकारे परस्मैपदे क्रियापदानाम् अन्ते ति, तः, अन्ति, सि, थः, थ, आमि, आवः, आमः इति ध्वनिः श्रूयते। तर्हि आगच्छन्तु अत्र किं किं क्रियापदं लट्लकारे अस्ति इति पश्यामः। अत्र प्रथमं वाक्यम् अस्ति तस्मिन् कोटरे एकः वृद्धः गृध्रः प्रतिवसति इति। वदन्तु अस्मिन् वाक्ये क्रियापदं किम्? आम्, सत्यं, प्रतिवसति इति। अत्र अन्ते किं श्रूयते? ति इति श्रूयते। ति इति प्रत्ययः कस्मिन् लकारे भवति? आम्, समीचीनं, ति इति प्रत्ययः लट्लकारे भवति। अतः प्रतिवसति इति क्रियापदस्य अधः रेखां कुर्मः। गृध्रः कोटरे प्रतिदिनं वासं करोति। अतः एव प्रतिवसति इति लट्लकारस्य प्रयोगं कुर्मः। अग्रे वाक्यम् अस्ति पक्षिणः तज्जीवनाय स्वाहारात् तस्मै किञ्चित् भोजनं ददति इति। अत्र लट्लकारस्य क्रियापदम् अस्ति ददति इति। पक्षिणः प्रतिदिनं गृध्राय आहारं यच्छन्ति। अतः एव ददति इति लट्लकारस्य प्रयोगः भवति। तेन असौ जीवति। प्रतिदिनं च पक्षिशावकानां रक्षणं करोति इति वाक्ये क्रियापदद्वयम् अस्ति, जीवति, करोति इति। अत्र ति इति प्रत्ययः अस्ति। अतः अत्र जीवति, करोति इति पदद्वयं लट्लकारे अस्ति। गृध्रः प्रतिदिनं जीवति, पुनः पुनः च रक्षणं करोति। अतः एव जीवति, करोति इति लट्लकारस्य प्रयोगः क्रियते। अग्रिमं वाक्यम् अस्ति एकः मार्जारः तत्र प्रविशति। अत्र क्रियापदं किमस्ति? अत्र क्रियापदं प्रविशति इति अस्ति। प्रविशति, अत्र अन्ते किं श्रूयते? अत्र अन्ते ति इति श्रूयते। प्रविशति, अत्र कः लकारः अस्ति? आम्, समीचीनम्, अत्र लट्लकारः अस्ति। अतः अत्र प्रविशति इति क्रियापदं रेखाङ्कितं कुर्मः। मार्जारः अपि पुनः पुनः प्रवेशं करोति स्म। अतः एव प्रविशति इति लट्लकारस्य प्रयोगः भवति। स गृध्रं प्रसादयति इति अग्रिमं वाक्यम् अस्ति। अस्मिन् वाक्ये लट्लकारस्य क्रियापदम् अस्ति प्रसादयति इति। मार्जारः गृध्रं पुनः पुनः प्रसन्नं करोति। अतः एव प्रसादयति इति लट्लकारस्य प्रयोगः
क्रियते। पक्षिशावकान् आक्रम्य कोटरमानीय प्रत्यहं खादति इति अन्तिमवाक्यम् अस्ति। अत्र किं क्रियापदम् अस्ति? अत्र खादति इति क्रियापदम् अस्ति। तर्हि अत्र कः लकारः अस्ति? आम्, समीचीनम्, अत्र लट्लकारः अस्ति। सः प्रतिदिनं पक्षिशावकानां खादनं करोति स्म। अतः एव खादति इति लट्लकारस्य प्रयोगः क्रियते। एवं प्रकारेण कथायाः अस्मिन् भागे वयं पश्यामः यत् क्रियाः प्रतिदिनम् अथवा पुनः पुनः जाताः सन्ति। अतः एव सर्वत्र लट्लकारस्य क्रियापदानां प्रयोगः कृतः अस्ति। एका छात्रा अस्ति। सा स्वमातुः दिनचर्यां सचित्रं वर्णयति। सा रूपाणि न जानाति। अतः कोष्ठके केवलं तत्र धातून् लिखति। किं क्रियापदानां निर्माणे भवन्तः अथवा भवत्यः तस्याः सहायतां करिष्यन्ति? अस्तु, प्रथमं वाक्यम् अस्ति मम माता प्रातः 5 वादने इत्यादि। अत्र कोष्ठके उत्तिष्ठ इति धातुः लिखितः अस्ति। उत्तिष्ठ इत्यस्य लट्लकारे प्रथमपुरुषे एकवचने उत्तिष्ठति इति क्रियापदं भवति। रिक्तस्थाने पूरयामः। मम माता प्रातः 5 वादने उत्तिष्ठति इति वाक्यं भवति। माता प्रतिदिनं प्रातः उत्थानं करोति। अतः एव उत्तिष्ठति इति लट्लकारस्य प्रयोगः क्रियते। सा मदर्थं पाकशालायां भोजनम् इति अग्रिमं वाक्यम् अस्ति। पच् इति धातुः कोष्ठके अस्ति। एतस्य लट्लकारे प्रथमपुरुषे पचति इति रूपं भवति। सा मदर्थं पाकशालायां भोजनं पचति इति वाक्यं भवति। माता प्रतिदिनं पाकशालायां पाकं करोति। अतः एव पचति इति लट्लकारस्य प्रयोगं कुर्मः। सा विद्यालये छात्रान् इति अग्रिमं वाक्यम् अस्ति। शिक्षै इति धातुः कोष्ठके अस्ति। एतस्य लट्लकारे प्रथमपुरुषे शिक्षयति इति रूपं भवति। सा विद्यालये छात्रान् शिक्षयति इति वाक्यं भवति। माता प्रतिदिनं विद्यालये शिक्षणं करोति। अतः एव शिक्षयति इति लट्लकारस्य प्रयोगं कुर्मः। अग्रिमं वाक्यम् अस्ति मध्याह्ने सा दूरदर्शने संस्कृतवार्ताम् इति। अत्र कोष्ठके श्रु इति धातुः लिखितः अस्ति। श्रु इत्यस्य लट्लकारे प्रथमपुरुषे एकवचने शृणोति इति क्रियापदं भवति। रिक्तस्थाने पूरयामः। मध्याह्ने सा दूरदर्शने संस्कृतवार्तां शृणोति इति वाक्यं भवति। माता प्रतिदिनं मध्याह्ने वार्तायाः श्रवणं करोति। अतः एव शृणोति इति लट्लकारस्य प्रयोगः क्रियते। सायंकाले सा आपणात् फलानि इति अग्रिमं वाक्यम् अस्ति। आनै इति धातुः कोष्ठके अस्ति। एतस्य लट्लकारे प्रथमपुरुषे आनयति इति रूपं भवति। सायंकाले सा आपणात् फलानि आनयति इति वाक्यं भवति। माता प्रतिदिनं फलानाम् आनयनं करोति। अतः एव आनयति इति लट्लकारस्य प्रयोगं कुर्मः। अग्रिमं वाक्यम् अस्ति सा रात्रौ
सर्वैः सह भोजनम् इति। अत्र कोष्टके कृ इति धातुः लिखितः अस्ति। कृ इत्यस्य लट्लकारे प्रथमपुरुषे एकवचने करोति इति क्रियापदं भवति। रिक्तस्थाने पूरयामः। सा रात्रौ सर्वैः सह भोजनं करोति इति वाक्यं भवति। माता प्रतिरात्रि सर्वैः सह भोजनं करोति। अतः एव करोति इति लट्लकारस्य प्रयोगः क्रियते। अग्रिमं वाक्यम् अस्ति ततः सा पित्रा मया च सह भ्रमणाय इति। अत्र कोष्टके गम् इति धातुः लिखितः अस्ति। गम् इत्यस्य लट्लकारे प्रथमपुरुषे एकवचने गच्छति इति क्रियापदं भवति। रिक्तस्थाने पूरयामः। ततः सा पित्रा मया च सह भ्रमणाय गच्छति इति वाक्यं भवति। माता प्रतिरात्रि भोजनानन्तरं भ्रमणार्थं गमनं करोति। अतः एव गच्छति इति लट्लकारस्य प्रयोगः क्रियते। दशवादने सा इति अग्रिमं वाक्यम् अस्ति। स्वप् इति धातुः कोष्टके अस्ति। एतस्य लट्लकारे प्रथमपुरुषे स्वपिति इति रूपं भवति। दशवादने सा स्वपिति इति वाक्यं भवति। माता प्रतिरात्रि दशवादने शयनं करोति। अतः एव स्वपिति इति लट्लकारस्य प्रयोगं कुर्मः। अग्रिमं वाक्यम् अस्ति मम माता मयि अत्यन्तम् इति। अत्र कोष्टके स्निह्य इति धातुः लिखितः अस्ति। स्निह्य इत्यस्य लट्लकारे प्रथमपुरुषे एकवचने स्निह्यति इति क्रियापदं भवति। रिक्तस्थाने पूरयामः। मम माता मयि अत्यन्तं स्निह्यति इति वाक्यं भवति। माता पुनः पुनः पुत्र्यां स्नेहं करोति। अतः एव स्निह्यति इति लट्लकारस्य प्रयोगः क्रियते। एवं प्रकारेण अस्मिन् संवादे अपि वयं दृष्टवन्तः यत् यत्र क्रिया पुनः पुनः भवति, प्रतिदिनं च भवति, तत्र लट्लकारस्य प्रयोगः भवति। अधुना अन्यत्र कुत्र लट्लकारस्य प्रयोगः भवति इति पश्यामः। पश्यन्तु, यावत् इति अव्ययस्य योगेऽपि लट्लकारः भवति। यावत् इति एकम् अव्ययपदम् अस्ति। अस्य अर्थः भवति जब तक इति। यत्र वाक्ये यावत् इति अव्ययपदं भवति, तत्र क्रियापदे लट्लकारः भवति। यथा वाक्यम् अस्ति यावत् अहम् आगच्छामि तावत् अत्रैव प्रतीक्षां करोतु इति। तावत् अर्थात् तब तक। वस्तुतः अस्मिन् वाक्ये भागद्वयम् अस्ति। यावत् अहम् आगच्छामि इति एकः भागः, तावत् अत्रैव प्रतीक्षां करोतु इति च द्वितीयः भागः। अत्र प्रथमः भागः उपवाक्यम् इत्यपि कथ्यते। अस्मिन् उपवाक्ये यावत् इति अव्ययपदम् अस्ति। अतः आगच्छामि इति लट्लकारस्य क्रियापदस्य प्रयोगः क्रियते। एवं वयं पश्यामः यत् यस्य उपवाक्यस्य प्रारम्भः यावत् इति अव्ययेन भवति, तत्र लट्लकारः भवति। इदानीम् अधोलिखितवाक्येषु वर्तमानकालिकक्रियापदानि रेखाङ्कितानि कुर्वन्तु। प्रथमं वाक्यम् अस्ति यावत् सिंहः त्वां पश्यति
तावत् दूरम् अपसर इति। अत्र उपवाक्यं यावत् सिंहः त्वां पश्यति इति अस्ति। अग्रे तावत् दूरम् अपसर इति अस्ति। वदन्तु, अत्र एतयोः वाक्ययोः मध्ये किं क्रियापदम् अस्ति? अत्र क्रियापदद्वयम् अस्ति, पश्यति, अपसर इति। एतयोः क्रियापदयोः मध्ये लट्लकारे क्रियापदं किम्? आम्, समीचीनम्। अत्र पश्यति इति क्रियापदं लट्लकारे अस्ति। रेखाङ्कितं कुर्मः। एवमेव यावत् मत्स्यजीविनः आगच्छन्ति तावत् इतः अन्यत्र गच्छत इति वाक्ये आगच्छन्ति। यावत् राजपुत्रः कनकसूत्रम् अवतारयति तावत् त्वं तत् उत्थाप्य इतः आनय इति वाक्ये अवतारयति। यावत् असौ सरः स्नातुं प्रविशति तावदेव महापङ्के निमग्नः जातः इति वाक्ये प्रविशति। यावदेव स्वपिति तावदेव मूषकाः आरुह्य अन्नं खादितुं प्रारब्धवन्तः इति वाक्ये स्वपिति। यावदेव मार्जारः प्रविशति सर्वे मूषकाः पलायिताः इति वाक्ये च प्रविशति इति एतानि क्रियापदानि लट्लकारे सन्ति। एवं वयं पश्यामः यत् सर्वत्र वाक्येषु आरम्भे यावत् इति अव्ययस्य प्रयोगः कृतः अस्ति। अतः एव उपवाक्येषु लट्लकारस्य क्रियापदानि दृश्यन्ते। अधुना लट्लकारस्य अन्तिमं प्रयोगं पश्यामः। नियमः एवम् अस्ति, यदि चेत् इति अव्यययोः योगेऽपि लट्लकारः भवति इति। अर्थात् यत्र उपवाक्ये यदि अथवा चेत् इति अव्ययं भवति तत्र लट्लकारस्य क्रियापदस्य प्रयोगः कर्तव्यः भवति। यदि अर्थात् अगर्। यदि इति अव्ययस्य यः अर्थः भवति सः एव अर्थः चेत् इति अव्ययस्य अपि भवति। एतत् अव्ययद्वयम् अपि समानार्थकमेव अस्ति। वाक्यम् अस्ति, यदि मेघाः भवन्ति तर्हि वर्षाः भविष्यन्ति इति। यदि अर्थात् अगर्, तर्हि अर्थात् तो। अस्मिन् वाक्ये अपि वाक्यद्वयम् अस्ति। यदि मेघाः भवन्ति इति उपवाक्यम् अस्ति, तर्हि वर्षाः भविष्यन्ति इति च द्वितीयं वाक्यम् अस्ति। वाक्ये क्रियापदद्वयम् अस्ति, भवन्ति, भविष्यन्ति इति। वाक्यस्य पूर्वभागे यदि इति अव्ययपदम् अस्ति। अतः एव भवन्ति इति लट्लकारस्य क्रियापदस्य प्रयोगः क्रियते। एवमेव वृष्टिः भवति चेत् बीजानि वपतु इति वाक्ये भवति। यदि रैलयानं समयेन आगच्छति तर्हि दिने एव तत्र प्राप्स्यामि इति वाक्ये आगच्छति। यदि शयित्वा पठसि शीघ्रं स्वप्स्यसि इति वाक्ये पठसि। मिष्टान्नं यच्छति चेत् शुभसमाचारं वक्ष्यामि इति वाक्ये यच्छति। सूर्यः उदेति चेत् वस्त्राणि क्षालयिष्यामि इति वाक्ये उदेति। मेघाः गर्जन्ति चेत् मयूराः नर्तिष्यन्ति इति वाक्ये गर्जन्ति इति। एतानि क्रियापदानि वर्तमानकाले अथवा लट्लकारे सन्ति। उपवाक्येषु सर्वत्र यदि अथवा चेत् इति अव्यययोः प्रयोगः कृतः अस्ति। अतः एव लट्लकारस्य क्रियापदानां प्रयोगः अपि सर्वत्र कृतः अस्ति। अधुना लट्लकारस्य विषये वयं एतावता यत् पठितवन्तः
तस्य मिश्रितम् अभ्यासं कुर्मः। अत्र पितुः पुत्रेण सह संवादः प्रदत्तः अस्ति। अस्य संवादस्य रिक्तस्थानानि पूरयामः। रिक्तस्थानेषु क्रियापदानि पूरणीयानि सन्ति। अतः कोष्ठकेषु धातूनां निर्देशः कृतः अस्ति। प्रथमं पिता पृच्छति, किम् आगतोऽसि पुत्र? पुत्रस्य उत्तरम् एवं भवति, आम् एष। कोष्ठके वयं पश्यामः यत् आगम् इति धातुः लिखितः अस्ति। एतस्य लट्लकारस्य क्रियापदस्य आवश्यकता रिक्तस्थाने अस्ति। आगच्छामि इति लट्लकारे भवति। रिक्तस्थाने पूरयित्वा वाक्यं भवति, आम् एष आगच्छामि इति। किमर्थम् आगच्छामि इति लट्लकारस्य प्रयोगः कृतः? आम्, समीचीनम्। यतः अत्र पुत्रस्य आगमनं वर्तमानकालस्य अतीव समीपे जातम् अस्ति। अतः लट्लकारस्य प्रयोगं कुर्मः। अधुना पिता किं वदति इति पश्यामः। यावत् अहं सज्जः तावत् अत्रैव तिष्ठ। कोष्ठके भू इति धातुः अस्ति। उपवाक्ये यावत् इति अव्ययम् अपि अस्ति। यावत् इति अव्ययस्य योगे अपि वर्तमानकालः भवति इति वयं पूर्वं पठितवन्तः। अतः भूधातोः लट्लकारस्य उत्तमपुरुषस्य एकवचनस्य भवामि इति क्रियापदं रिक्तस्थाने पूरयामः। यावत् अहं सज्जः भवामि तावत् अत्रैव तिष्ठ इति वाक्यं भवति। पुत्रः वदति, यदि मया अपि तर्हि शीघ्रमेव सज्जः भवेयम्। अत्र उपवाक्ये यदि इति अव्ययम् अस्ति। यदि इति योगे अपि लट्लकारः भवति इति पूर्वं वयं ज्ञातवन्तः। अतः आगम् इति धातोः आगम्यते इति लट्लकारस्य क्रियापदं रिक्तस्थाने पूरयामः। यदि मया अपि आगम्यते तर्हि शीघ्रमेव सज्जः भवेयम् इति वाक्यं भवति। ततः पिता वदति, अथ किं तव स्वसा तु पुनः पुनः तत्र सज्जताम्। वाक्ये पुनः पुनः कार्यस्य विषये उक्तम् अस्ति। यत् कार्यं पुनः पुनः भवति तत्र अपि लट्लकारस्य प्रयोगः भवति इति वयं पूर्वं पठितवन्तः। अतः कृधातोः करोति इति लट्लकारस्य क्रियापदं रिक्तस्थाने स्थापयामः। तव स्वसा तु पुनः पुनः तत्र सज्जतां करोति इति वाक्यं भवति। पुत्रः पृच्छति, पितः अथ कुत्र गमिष्यावः? पिता वदति, किं विस्मरति? नूनं पुत्तलिकानृत्यं द्रष्टुमेव। पुत्रः पुनः पृच्छति, पितः किं पुत्तलिका प्रतिदिनं स्वयम् अथवा कोऽपि चालयति? कोष्ठके चल् इति धातुः अस्ति। चलति इति लट्लकारस्य क्रियापदं रिक्तस्थाने स्थापयामः। किं पुत्तलिका प्रतिदिनं स्वयं चलति अथवा कोऽपि चालयति इति वाक्यं भवति। किमर्थम् अस्मिन् रिक्तस्थाने लट्लकारस्य क्रियापदं पूरितम्? सम्यक्, यतः पुत्तलिकायाः चलनं प्रतिदिनं भवति। अतः एव चलति इति लट्लकारस्य प्रयोगः क्रियते। पिता वदति, सूत्रधारः तां चालयति। पुत्रः पुनः वदति, पितः उदयपुरस्य सभागारे तु पुत्तलिकाः प्रतिदिनमेव मृदङ्गं मधुराणि गीतानि च। अत्र प्रथमे कोष्ठके नृत्य इति धातुः अस्ति।
अतः नृत्यन्ति इति लट्लकारस्य क्रियापदं प्रथमे रिक्तस्थाने पूरयामः। द्वितीये कोष्ठके वादै इति धातुः अस्ति। अतः वादयन्ति इति लट्लकारस्य क्रियापदं द्वितीये रिक्तस्थाने पूरयामः। तृतीये कोष्ठके गाय् इति धातुः अस्ति। अतः गायन्ति इति लट्लकारस्य क्रियापदं तृतीये रिक्तस्थाने पूरयामः। पुत्तलिकाः प्रतिदिनमेव नृत्यन्ति, मृदङ्गं वादयन्ति, मधुराणि गीतानि च गायन्ति इति वाक्यं भवति। अधुना प्रवृत्तं वास्तविकं संवादं शृण्वन्तु। किम् आगतोऽसि पुत्र? आम्, एष आगच्छामि। तावत् अत्रैव तिष्ठ, यावदहं सज्जः भवामि। यदि मयापि आगम्यते तर्हि शीघ्रमेव सज्जः भवेयम्। अथ किम्? तव स्वसा तु पुनः पुनः तत्र सज्जतां करोति। पितः, अथ कुत्र गमिष्यावः? किं विस्मरसि? नूनं पुत्तलिका नृत्यं द्रष्टुमेव। पितः, किं पुत्तलिका स्वयं चलति अथवा कोऽपि चालयति? पुत्र, सूत्रधारः तां चालयति। पितः, उदयपुरस्य सभागारे तु पुत्तलिकाः प्रत्यहमेव नृत्यन्ति, मृदङ्गं वादयन्ति, मधुराणि गीतानि च गायन्ति। पुत्र, तत् सर्वं पृष्ठभूम्याः एव क्रियते। अहो, निपुणता सूत्रधाराणाम्। मित्राणि, एवं प्रकारेण लट्लकारस्य प्रयोगं वयं विभिन्नेषु अर्थेषु कर्तुं शक्नुमः। उक्तानां नियमानां प्रयोगं यदि वयं दैनिकव्यवहारे कुर्मः तर्हि भाषायाः सौष्ठवं वर्धेत, विकासः च जायेत। एतावता षष्ठाभ्यासस्य द्वितीयः भागः समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।